यज्जाग्रतो दूरमुदयितु सर्वं तदु सुप्तस्य तथैवैति दूरङ्गमं ज्योतिषां ज्योतिरेकन्तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीषिणो यज्ञे कृण्वन्ति विदथेषु धीराः यदपूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्च यज्ज्योतिरन्तरमृतं प्रजासु यस्मान्न ऋते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत् परिगृहीतममृतेन सर्वम् येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामयजूगुंषि यस्मिन् प्रतिष्ठिता रथनाभाविवाराः यस्मिंश्चित्तगं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुषारथिरश्वानि वयन्मनुष्यान्मे नीयुते पशुभिर्वाजिनीव हृत्प्रविष्टै यदचरय्यविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु ॐ शान्ति शान्ति शान्तिः।